ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಪಾರಾಯಣ ಮಾಡಿರುವ ಮಂತ್ರ ತುಂಬಾ ವಿಶೇಷ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ಏಕೆಂದರೆ ಇದು ಶ್ರೀ ಬಟುಕ ಭೈರವ ದೇವರ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಭೈರವ ದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡುತ್ತಾರೋ ಅವರ ದೇಹಕ್ಕೆ ಸದಾ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ, ಸುಖ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ದುಃಖ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ನವಗ್ರಹ ದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಆದರೆ ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಸೌಂದರ್ಯವರ್ಧನೆಗೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಕಿತ್ತಳೆ ಹಣ್ಣಿನ ಸಿಪ್ಪೆಯನ್ನು ಹಸಿಯಾಗಿರುವಾಗಲೇ ಮುಖದ ಮೇಲೆ ಹಾಕಿ ಉಜ್ಜಿದರೆ ಮುಖದಲ್ಲಿರುವ ಕಲೆಗಳು, ಮೊಡವೆಗಳು ತುಂಬಾ ಬೇಗ ಹೋಗುತ್ತವೆ. ಜೊತೆಗೆ ಚರ್ಮದ ಕಾಂತಿಯು ಹೆಚ್ಚುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಬಟುಕ ಭೈರವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्रीबटुकभैरवाय नमः। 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 देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः। देवेशी देहरक्षार्थं कारणं कथ्यतां ध्रुवम्। ॐ श्री बटुकभैरवाय नमः।